श्री गणेशाय नमः। श्री कृष्णाष्टकम्। श्रियाश्लिष्टो विष्णुः स्थिरचरवपुर्वेदविषयो धियां साक्षी शुद्धो हरिरसुरहन्ताब्जनयनः गदीशङ्खी चक्री विमलवनमाली स्थिररुचिः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः यतः सर्वं जातं वियदनिलमुख्यं जगदिदं स्थितौ निःशेषं यो वति निजसुखांशेन मधुहा लये सर्वं स्वस्मिन् भारति कलयायस्तु स विभुः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः असूनायम्यादौ यमनियममुख्यैषु करणैर्निरुध्येदं चित्तं हृदि विलयमानीय सकलं यमीड्यं पश्यन्ति प्रवरमतयो यायिनमसौ शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः पृथिव्यां तिष्ठन्यो यमयति महीं वेदनधरा यमित्यादौ वेदो वदति जगतामीशममलं नियन्तारं ध्येयं मुनिसुरनृणां मोक्षदमसौ शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः महेन्द्रादिर्देवो जयति दितिजान् यस्य बलतो न कस्य स्वातन्त्र्यं क्वचिदपि कृतौ यत्कृतिमृते कवित्वादेर्गर्वं परिहरति योऽसौ विजयिनाम् शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः विनायस्य ध्यानं व्रजति पशुतां सुकरमुखाम् विनायस्य ज्ञानं जनिमृतिभयं याति जनता विनायस्य स्मृत्या कृमिशतजनिं याति स विभुः शरण्यो लोकेशो
मम भवतु कृष्णोक्षिविषयः नरातङ्कोत्तङ्कः शरणशरणो भ्रान्तिहरणो घनश्यामः वामो व्रजशिशुवयस्योऽर्जुनसखः स्वयंभूर्भूतानां जनकौसिताचारसुखदः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः यदा धर्मग्लानिर्भवति जगतां क्षोभकरणी तदा लोकस्वामी प्रकटितः वपुषेतु धृगजः सतां धाता स्वच्छो निगमगणगीतो व्रजपतिः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः इति हरिरखिलात्मा राधितः शङ्करेण श्रुतिविशदगुणोऽसौ मातृमोक्षार्थमाद्यः यतिवरनिकटे श्रीयुक्त आविर्बभूव स्वगुणवृतः उदारः शङ्खचक्राब्जः श्रियाश्लेष्टो विष्णुः स्थिरचरवपुर्वेदविषयो धियां साक्षी शुद्धो हरिरसुरहन्ताब्जनयनः गदीशङ्खी चक्री विमलवनमाली स्थिररुचिः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः यतः सर्वं जातं वियदनिलमुख्यं जगदिदम् स्थितौ निःशेषं यो वति निजसुखांशेन मधुहा लये सर्वं स्वस्मिन् भारति कलयायस्तु स विभुः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः असूनायम्यादौ यमनियममुख्यैः सुकरणैर्निरुध्येदं चित्तं हृदि विलयमानीय सकलं यमीड्यं पश्यन्ति प्रवरमतयो यायिनमसौ शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः पृथिव्यां तिष्ठन्यो
यमयति महीं वेदनधरा यमित्यादौ वेदो वदति जगतामीशममलं नियन्तारं ध्येयं मुनिसुरनृणां मोक्षदमसौ शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः महेन्द्रादिर्देवो जयति दितिजान् यस्य बलतो न कस्य स्वातन्त्र्यं क्वचिदपि कृतौ यत्कृतिमृते कवित्वादेर्गर्वं परिहरति योऽसौ विजयिनाम् शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः विनायस्य ध्यानं व्रजति पशुतां सुकरमुखाम् विनायस्य ज्ञानं जनिमृतिभयं याति जनता विनायस्य स्मृत्या कृमिशतजनिं याति स विभुः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः नरातङ्कोत्तङ्कः शरणशरणो भ्रान्तिहरणो घनश्यामः वामो व्रजशिशुवयस्योऽर्जुनसखः स्वयंभूर्भूतानां जनकौसिताचारसुखदः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः यदा धर्मग्लानिर्भवति जगतां क्षोभकरणी तदा लोकस्वामी प्रकेटे तव पोषेतु धृगजः सतां धाता स्वच्छो निगमगणगीतो व्रजपतिः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः इति हरिरखिलात्मा राधितः शङ्करेण श्रुतिविशदगुणोऽसौ मातृमोक्षार्थमाद्यः यतिवरनिकटे श्री युक्त आविर्बभूव स्वगुणवृतः उदारः शङ्खचक्राब्जः श्रियाश्लेष्टो विष्णुः स्थिरचरवपुर्वेदविषयो
बुद्ध्यां साक्षी शुद्धो हरिरसुरहन्ताब्जनयनः गदीशङ्खी चक्री विमलवनमाली स्थिररुचिः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः यतः सर्वं जातं वियदनिलमुख्यं जगदिदं स्थितौ निःशेषं यो वति निजसुखांशेन मधुहा लये सर्वं स्वस्मिन् हरति कलयायस्तु स विभुः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः असूनायम्यादौ यमनियममुख्यैषु करणैर्निरुध्येदं चित्तं हृदि विलयमानीय सकलं यमीड्यं पश्यन्ति प्रवरमतयो यायिनमसौ शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः पृथिव्यां तिष्ठन्यो यमयति महीं वेदनधरा यमित्यादौ वेदो वदति जगतामीशममलं नियन्तारं ध्येयं मुनिसुरनृणां मोक्षदमसौ शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः महेन्द्रादिर्देवो जयति दितिजान् यस्य बलतो न कस्य स्वातन्त्र्यं क्वचिदपि कृतौ यत्कृतिमृते कवित्वादेर्गर्वं परिहरति योऽसौ विजयिनाम् शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः विनायस्य ध्यानं व्रजति पशुतां सुकरमुखाम् विनायस्य ज्ञानं जनिमृतिभयं याति जनता विनायस्य स्मृत्या कृमिशतजनिं याति स विभुः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः नरातङ्कोत्तङ्कः शरणशरणो भ्रान्तिहरणो
घनश्यामः वामो व्रजशिशुवयस्योऽर्जुनसखः स्वयंभूर्भूतानां जनकौसिताचारसुखदः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः यदा धर्मग्लानिर्भवति जगतां क्षोभकरणी तदा लोकस्वामी प्रकटितः वपुषेतु धृगजः सतां धाता स्वच्छो निगमगणगीतो व्रजपतिः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः इति हरिरखिलात्मा राधितः शङ्करेण श्रुतिविशदगुणोऽसौ मातृमोक्षार्थमाद्यः यतिवरनिकटे श्रीयुक्त आविर्बभूव स्वगुणवृतः उदारः शङ्खचक्राब्जहस्तः